देवी नारायणीयं दशकं 35। भाग्योदये त्रीणि भवन्ति नूनं मनुष्यता सज्जनसङ्गमश्च त्वदीयमाहात्म्यकथाश्रुतिश्च यतः पुमांस्त्वत्पदभक्तिमेति ततः प्रसीदस्य किलार्थकामान् भक्तस्य यच्छस्य भयं च मातः क्षमां कृतागस्सु करोषि चार्यः अन्योन्यवैरं शमयस्य नीह दुष्कीर्तिभीत्यावृतया कुमार्या त्यक्तं तटिन्यां सुतमर्कलब्धं सम्प्रार्थिता त्वं परिपालयन्ति प्रादर्शयस्वं करुणाप्रवाहम् सुतान् कुरुक्षेत्ररणे हतान् स्वान् दिदृक्षवे मातृगणाय कृष्णः सम्प्रार्थितस्त्वत्करुणाभिषिक्तः प्रदर्शयः सर्वान् समतोषयच्च वणिक्सुशीलः खलु नष्टवित्तो व्रतं चरन् प्राङ्नवरात्रमार्यः त्वां देवी सम्पूज्य दरिद्रभावान् मुक्तक्रमाद्वित्तसमृद्धिमापः देवद्रुहो देविरणे त्वयैव दैत्याहता गर्हितधर्मशास्त्राः प्रह्लादमुख्यान् असुरान् स्वभक्तान् देवांश्च सन्त्यक्तरणानकार्षीः पुरन्दरे पापतिरोहिते तत्स्थानादिरूढा नहुषा स्मरार्तात् भीता शशी त्वां परिपूज्य दृष्ट्वा पतिं क्रमाद् भीतिविमुक्तिमाप शप्तो वसिष्ठेन निमिर्विदेहो भूत्वापि देवी त्वदनुग्रहेण ज्ञानं परं प्राप निमे प्रयोगात् निमेषिणो जीवगणा भवन्ति हा भार्गवा लोभविकोपचित्तैः प्रपीडिताः हयवंशजातैः हिमाद्रिमाप्ता भवतीं प्रपूज्य प्रसाद्य भीते खलु मुक्तिमापुः दस्रो युवानां च वनं पतिं च समानरूपानभिदृश्य मुग्ध सती सुकन्या तव संस्मृताय भक्त्या प्रसादात् स्वपतिं व्यजानात् सत्यव्रतो विप्रवधू प्रसह्य हर्तानिरस्तो जनकेन राज्यात् वसिष्ठशब्दोऽपि तव प्रसादात् राज्येऽभिषिक्तो तदिवं गतश्च हा हा हरिश्चन्द्र नृपो विपत्सो मग्नशताक्षीं परदेवतां त्वां संस्मृत्य सद्यः स्वविपिन्नवृत्तः कारुण्यतस्ते सुरलोकमाप अगस्त्य पूजां परिगृह्य देवी विभासि विन्ध्याद्रिनिवासिनी त्वं द्रक्ष्ये कदा त्वां मम देहि भक्तिं कारुण्यमूर्ते सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।